सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयं सूर्यस्पर्धकिरीटमूर्ततिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसिदोल्लासं सुनासापुडं गण्ड्योदन्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभं त्वद्ध्रुवं वनमाल्यहारपडल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीत श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तव आर्तिस्थितं पडन्तो नामानि प्रमदवरसिन्धौ निबदिताः स्वरन्दो रूपं ते वरदगतयन्तो गुणकदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिजते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते दशकं 17 ध्रुवचरितम् उत्तानपाद नृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरदादृदासा त्वामेव नित्यमगदिः शरणं गदाभूत् अङ्गेऽपि दुःसुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुधोधिरोष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूयां त्वन्मोहिते पितरि पश्यति दारपश्ये दूरं दुरुक्तिः निगतः स गतो निजम्बां साभिस्वकर्मगतिसन्दरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारद निवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननादे तादे विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्वितचित्तवृत्तौ बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत्तपोबलनिरुश्चसिते दिगन्धे देवार्ततिस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीतमदे पुरस्तात् आविर्बभूविद विभो गरुडानिधिरूढा त्वद्वर्षनप्रमदभारतरङ्गितं तं भृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तदादरेण तावद्विबोधविमलं प्रणुबन्धमेनम् आभाषस्था स्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्युच्युषी त्वयि गते नृपनं धनोऽसौ आनन्दिदाखिल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गदे च वनमादृतराज्यभारः यक्षेण देवनिगते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढमावृणनोन्महात्मा अन्धे भवत्पुरुषनीदभिमानयातः मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वादालयादिवनुरुन्दिममामयौखान् दशकं 18 पृथु चक्रवर्ती चरितम् जातस्य ध्रुवकुल एवं तुङ्गकीर्तेः अङ्गस्य भजनिसुधसवेन नामाकां यद्दोषव्यतितमति सद्राजवर्यः त्वत्पादे निखितमना वनं गतोऽभूत् पापोऽपि किदिदलपालनाय वेनः पौराद्यै उपनिहितः कठोरवीरः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यन्यरौसीत् सम्प्राप्ते हितगदनाय तापसौख्ये मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनक तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताखे परिमितताददोरुदण्डात् दोर्दण्डे परिमितिते त्वामविरासीः पृथुचक्रवर्ती की जय।
विख्यातप्रतिहृति तापसोपदिष्टैः सूदादे परिणुत भाविभूरिवीर्यः मेनार्त्या कबलितसम्पदं दरित्रीम् आक्रान्तं निज दुष्धनुषा समामकार्षीकीं भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवादे समुचितचारुभाजनेषु अन्नादीन्यभिलषति तानि यानि यातानि स्वच्छन्दं सुरभिदन्नु मधुदूसहस्त्वम् आत्मानं यदिजयकरैस्त्वयि त्रिदमादामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमक एत्यनीचवेशः हृत्वा शं तव तनयात् पारिजोद्भूत् देवेन्द्रं मुहुरिदिवाजिनं हरन्दं वक्नौ तौ मुनिवरमण्डले जुहूषौ वृन्दाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षदा स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गादेविहितपदकदाभिदेव सत्रस्त्वं मुनिनिवकं हितानि शंसन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्ताद् विज्ञानं सनकमुदोदितं ददानः स्वात्मानं स्वयमगमोपनादसेवी तत्तादृक्पृथुवपुरीश सत्वरं ने रोगौकं प्रशमय बाधगे कवासन् सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द